ददात्यग्निवे सामाग्निवर्णात्तमदाज्वलन्ते वैरोचने कर्मबले दुष्टा दुर्गा देवी शरणमहं प्रपद्ये सुधारितसे नमः अर्पयत्वा माधवनिन्द्रक्षवन्तान् चित्रं रामं ग्रीवाय अगागस्तिदक्षिणे सविते धूम दुर्गायै नमः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् నీ పాటుకు అంత అభిషేకాలు చేసుకుపోతాడో దీంట్లోనే నేను సూక్తం చూపుతున్నా అశ్వశ్రీమన్మహ మాతృస్వరూపేణ జాతవేదసే సునామ మామ సోమమరాయతి నితాతి వేద క్షణపరిషంతాని దుర్గాని విశ్వా నామేవ సింధు దురితగ్ని తామగ్నివర్ణాం తమసాజ్వలంతే వైరోచనేన కర్మ ఫలేషు జుష్ణాం దుర్గాదేవి శరణం ప్రపద్యే सुतरिसते नमः अज्ञातत्वपारायणो नव अश्वनो सरस्वती दुर्गानि विश्वा भूषातबिन्दु दुर्गानि विश्वभूषभतो बहुलनः ऊर्वा भवतो कायतनाय संशय विश्वनोनेन दुर्गाना जातवेदसोऽसितो नामतो सरिषतिः अग्निप्रज्वालन्तान भवतिः नृत्यान जगतां समग्रत्यो न वेममः परमा दृश्यातान वर्धते दुर्गानि तपस्वरदग्निः प्रदश्नो कवितेतनानुग्नमस्यानं भगवतिः श्री गुरु राघवेंद्र स्वामी देवता हरिद्राभिषेक पूज्यां समर्पयामि चंद्रादित्यधरणि दिव्य ज्योतिर्नमोस्तुते सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्यत्र्यंबके गौरी नारायणि नमोस्तुते वां प्रदक्षिणा तेन देवेतश्चोतेन सदातते नमस्तश्चोतेन सवतो तमेवो विप्रया न स्वग्नेन नग्नस्यातान भगवते ग्रोपद्यश्चेतेन तवेन्द्रो विष्णुरो नमस्यति नाकस्यातान सवासान वैष्णवो लोको न इवं वादायते कात्यायनी च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात् ब्राह्म्ये नमः महेश्वर्ये नमः कौमार्ये नमः वारह्ये नमः वैष्णव्ये नमः इंद्राणिये नमः छं चामुण्डाये नमः अमृतोमस्तो परब्रह्मस्यानन्तं भगवतिः परमात्मं देवतान तत्रानुग्रमस्यानन्तं भगवतिः शिवे सर्वार्थसाधके शरण्यत्र्यंबके गौरी नारायणि नमोस्तुते अमृतोमस्तो परब्रह्मस्यानन्तं भगवतिः परमात्मनुग्रह श्रीमन्महागुरु राघवेंद्र स्वामी समेताभ्यो नमः दुर्गा सूक्तपारायणिक पूज्या समर्पयामि चंद्रादित्यधरणि दिव्य ज्योति नमोस्तुते नमस्यानंतं भगवते